Namaskaram. These 8 mantras are from Atharvaveda, 1st Kanda, 12th and 13th Sukta, having 4 mantras each. This is addressed by Rishi Bhrigu Angiras. This is popularly called Roga Nivarana Suktam. As per the Atharvaveda text, it is believed that this Vedic chant is capable of curing or tackling all types of diseases caused by rain, lightning, thunder, sunlight and heat. More specifically, to all joints in the body, cough, fever and headache. Seekers may listen to this chant along with their doctor prescribed treatment plan. The brief meaning of these mantras are given at the end of this video. This powerful Vedic chant is rendered by Sri Mahesh Ganapadigal in the left, Sri Raghavendra Ganapadigal in the right, and Sri K. Suresh in the center. The chant is repeated twice, once with 2 voices in a lower pitch and once more with 3 voices in a higher pitch. Thanking you. Namaskaram. जरायुजः प्रथमवुश्रियो वृषावातभ्रजास्तनयन्नेति वृष्ट्या स नो मृणाति तन्वरुजुगो रुजन्यये कमोजस्त्रेधावीचक्रमे अङ्गे अङ्गे शोचिषा शिश्रियाणन्नमस्यन्तस्त्वा हविषा विधेम अङ्कान् समङ्कान् हविषा विधेमयो अग्रभीत् पर्वा अस्याग्रभीता मुञ्चशीर्षक्या उत कासयेनं परुष्परुराविवेशायो अस्य यो अभ्रजावातजायश्च शुष्मो वनस्पतीन् सचताम् पर्वतांश्च शम्मे परस्मै गात्रायशमस्त्ववराय मे शम्मे चतुर्भ्यो अङ्गेभ्यः शमस्तु तन्वे मम नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते अस्त्वश्मने येनादूडाशे अस्यसि नमस्ते प्रवतो न पाद्यतस्तपः समूहासि मृडयानस्तनोभ्यो मयस्तोकेभ्यः स्कृधि प्रवतो न पान्नमजेवास्तु तुभ्यन्नमस्ते हेतये तपूषे च कृण्मः विद्मते धाम परमं गुहायत्समुद्रे अन्तर्निहिताशिनाभिः यान् त्वा देवा असृजन्त विश्वयिषुं कृण्वाना असनाय धृष्णुम् सा नो मृडविदथे गृणाना तस्यै ते नमो अस्तु देवी जरायुजः प्रथमवुश्रियो वृषावातभ्रजास्तनयन्नेति वृष्ट्या स नो मृणाति तन्वरुजुगो रुजन्य एकमोजस्त्रेधावीचक्रमे अङ्गे अङ्गे शोचिषा शिश्रियाणन्नमस्यन्तस्त्वा हविषा विधेम अङ्कान् समङ्कान् हविषा विधेमयो अग्रभीत् पर्वा अस्याग्रभीता मुञ्चशीर्षक्त्या उत कासयेनं परुष्परुराविवेशायो अस्य यो अभ्रजावातजायश्च शुष्मो वनस्पतीन् सचताम् पर्वतांश्च शम्मे परस्मै गात्राय समस्त्ववराय मे
शम्मे चतुर्भ्यो अङ्गेभ्यः शमस्तु तन्वे मम नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते अस्त्वश्मने येनादूडाशे अस्यसि नमस्ते प्रवतो न पाद्यतस्तपः समूहसि मृडयानस्तनूभ्यो मयस्तोकेभ्यः स्कृधी प्रवतो न पान्नमयेवास्तु तुभ्यं नमस्ते हेतये तपूषे च कृण्मः विद्मते धाम परमं गुहायत्समुद्रे अन्तर्निहितासि नाभिः यान् त्वा देवा असृजन्त विश्व इषुं कृण्वाना असनाय धृष्णुम् सा नो मृडविदथे गृणाना तस्यै ते नमो अस्तु देवी। ॐ